नमस्कारः। ईपीजी पाठशालायां भवतां समेषां पुनरेकवारं स्वागतम्। अहं श्यामदेवमिश्रः राष्ट्रीयसंस्कृतसंस्थाने मुक्तस्वाध्यायपीठे ज्योतिषशास्त्रे वरिष्ठसहायकाचार्योऽस्मि। मित्राणि, अद्य होराशास्त्रस्य तृतीयम् अध्यायं राशिप्रभेदनामधेयं पठामः। अयि भो प्रेयांसच्छात्राः, गते द्वितीये पाठे भवद्भिः कालपुरुषस्य आत्मादिविभागाः, ग्रहाणां पर्यायशब्दाः, तेषां विविधानि स्वरूपाणि च इति एते विषयाः अधिगताः। सम्प्रति अस्मिन् तृतीये अध्याये मुख्यतया ग्रहाणाम् उच्चनीचादिविभागाः, 12 भावानां पर्यायशब्दाः, 12 राशीनां बलनिर्णयश्च इति एते विषयाः मुख्यतया भवद्भिः अध्येष्यन्ते। मित्राणि, भगवतो वेदस्य नेत्राङ्गभूतत्वात् ज्योतिषशास्त्रम् अति महत्वाधायि विद्यते। यथा नेत्रमन्तरा निखिलैहिकप्रपञ्चाञ्चितजगतः प्रत्यक्षदर्शनं न जातु सम्भावि तस्य दृग्गोचरीभूतत्वात्, तथैव ज्योतिषशास्त्रीयं नेत्रं विना जीवनस्य भूतभावि विषयकं निखिलं वृत्तान्तं न उद्भावितं स्यात्। अतः ज्योतिषशास्त्रस्यास्य वैशिष्ट्यम् एवं प्रत्यपादि भास्कराचार्येण। वेदचक्षुः किलेदं स्मृतं ज्योतिषं मुख्यता चाङ्ग्यमध्यस्य तेनोच्यते संयुतोऽपीतरैः कर्णनासादिभिश्चक्षुषाङ्गेन हीनो न किञ्चित्करः। अर्थात् कर्णनासादिभिश्च युक्तः सन् यदि कश्चन मनुष्यः चक्षुषाङ्गेन हीनः स्यात् तर्हि सः किमपि कर्तुं न पारयेत्। तथैव सर्वेषां वेदाङ्गानाम् अध्ययनं कृत्वापि यदि ज्योतिषशास्त्रस्य अध्ययनं न कृतं स्यात् तर्हि सोऽपि जनः अकिञ्चित्कर इव। एतादृशस्य ज्योतिषशास्त्रस्य त्रिस्कन्धात्मकस्य अन्यतमः स्कन्धः वर्तते फलितस्कन्धः। अस्य फलितस्कन्धस्यापि मुख्यतया 5 भेदाः: जातकं, ताजिकं, प्रश्नः, शकुनः, मुहूर्तश्चेति सन्ति। एतैः भेदैः जातकस्य आजन्ममृत्युपर्यन्तं फलादेशः, आजन्ममृत्युपर्यन्तं फलादेशः कुण्डल्याधारेण क्रियते। तदर्थं कुण्डल्याः अपि 4 मुख्यभेदाः सन्ति। तत्र आधानकुण्डली, प्रश्नकुण्डली, लग्नकुण्डली, वर्षकुण्डली च इति। एतेषु आधानादिलग्नेषु आकाशस्थसूर्यादिग्रहाणां तत्तद् राशिषु स्थितिवशात् लग्नादि 12 भावानाम् आदौ कुण्डल्यां स्थितिः निर्धार्यते। एतेषु भावेषु तत्रस्थराश्याधारेण ग्रहाः उच्चादिस्थानबलैः, दिग्बलैः एवं इतरैः बलैः अन्विताः तत्तद्भावानां शुभाशुभफलप्रदाः भवन्ति। ग्रहाणाम् उच्चनीचविभागः। ग्रहाणाम् उच्चनीचस्थानानि च भवन्ति। तत्र प्रश्नः समायाति यत् के ग्रहाः कस्मिन् स्थाने स्थिताः सन्तः उच्चङ्गताः भवन्ति तथा कुत्र भूत्वा ते नीचङ्गताः भवन्ति। तदानीं समाधानार्थम् इदमुच्यते यत् सर्वे ग्रहाः महाकाशे भ्रमणं कुर्वन्ति। तत्र काल्पनिकाः राशयः सन्ति। यदा ग्रहाः भ्रमणं कुर्वन्तो महाकाशे सर्वोच्चस्थाने गच्छन्ति तदा तत्र ये काल्पनिकाः राशयः भवन्ति ते राशयः तेषां ग्रहाणाम् उच्चस्थानानि भवन्ति। परन्तु सिद्धान्तदृष्ट्या अवलोकनेन सम्प्रति फलितशास्त्रे ग्रहाणाम् उच्चस्थानानि यानि सन्ति तानि प्रायः यन्त्रे दृक्सिद्धानि न भवन्ति। तत्र हेतुरस्ति सायननिरयणभेदौ। सायननिरयणयोः चर्चा सिद्धान्तज्योतिषे बृहद्रूपेण प्राप्यते।
अतः अत्र केवलं शास्त्रे अर्थात फलितज्योतिषे यदुद्धृतं तद् वर्ण्यते। तद् यथा सर्वप्रथमम् उच्चनीचस्थानं केवलं सप्तग्रहाणामेव वर्णितमस्ति। तत्र राहुकेत्वोः छायाग्रह भवितुं तयोः उच्चनीचस्थाने न वर्णिते स्तः। अत्र बृहज्जातकाकारेण वराहमिहिराचार्येण ग्रहाणाम् उच्चनीचराशयः एवम् उक्ताः श्लोकरूपेण। अजवृषभमृगाङ्गनाकुलीराः झषमणिजौ च दिवाकरादितुङ्गाः दशशिखिमनुयुक्तिथीन्द्रियांशैः त्रिनवकविंशतिभिश्च तेस्तनीचाः इति। प्रस्तुतश्लोके अजः अर्थात् मेषः, वृषभः अर्थात् वृषः वृषराशिः, मृगः अर्थात् मकरराशिः यतो हि तस्य आस्यं मृगवदेव भवति अतः मृगः। अंगना, अंगना अर्थात् कन्या अर्थात् कन्या राशिः। कुलीरः अर्थात् कर्कटराशिः कर्कराशिः वा। झषः मीनराशिः, वणिक् तुलाराशिः। एवं क्रमेण ये राशयः सन्ति ते दिवाकरादितुङ्गाः अर्थात् भास्करादिग्रहक्रमेण तत्तदंशेषु उच्चङ्गताः वा परमोच्चङ्गताः भवन्ति। अर्थात् मेषराशौ सूर्यः, वृषराशौ चन्द्रः, कन्याराशौ बुधः, कर्कटराशौ गुरुः, मीनराशौ शुक्रः, तुलाराशौ शनिः। एते ग्रहाः एतेषु राशिषु उच्चङ्गताः भवन्ति। एतेषु राशिषु क्रमेण 10, 3, 28, 15, 5, 27, 20 एतेषु राशिषु क्रमेण 10, 3, 28, 15, 5, 27, 20 एतेषु अंशेषु अर्थात दशमे अंशे, तृतीये अंशे, अष्टाविंशे, विंशे, पंचदशे, पंचे, सप्तविंशे क्रमेण सूर्यादिग्रहाः परमोच्चङ्गताः भवन्ति। तथा एतेभ्यः राशिभ्यः सप्तमराशौ तत्तदंशेषु एते ग्रहाः नीचस्थाः भवन्ति। सम्प्रति वर्गोत्तमनवांशः। मित्राणि, नवांशः अर्थात् नवमः अंशः। एकस्य राशेः यदा नवभागाः क्रियन्ते तदा एकैकः भागः एकः नवांशः नवमांशः वा इति उच्यते। यस्य मानं 20 कला 3 अंशाः इति भवति। तत्र यतो हि नवनवांशाः भवन्ति, तेषु नवनवांशेषु ग्रहः कस्मिंश्चित् नवांशविशेषे गत्वा वर्गोत्तमो भवति। अर्थात् प्रत्येकं ग्रहस्य एकः नवांशः वर्गोत्तमनवांशः भवति। वर्गोत्तमशब्दः उत्कृष्टबोधकः अस्ति। जन्मपत्रिकानिर्माणकाले यदा ग्रहः वर्गोत्तमे भवति तदा उत्तमं फलं ददाति। परन्तु केन प्रकारेण वर्गोत्तमः भवति? यदि ग्रहाः चरराशिषु भवेयुः तदा तस्य प्रथमनवांशाधिपतिः एव वर्गोत्तमस्थानं भवति। अर्थात् चरराशौ यदि कोऽपि ग्रहः स्यात् तर्हि चरराशिषु अथवा चरराशौ असौ यदि प्रथमे नवांशे स्यात् तर्हि सः ग्रहः वर्गोत्तमनवांशगतः भविष्यति। यदा ग्रहाः स्थिरराशिषु भवेयुः तदा यत्र ते स्थिताः भवेयुः तस्मात् राशेः पंचमः नवांशः वर्गोत्तमनवांशः भवति। यथा कल्प्यतां सूर्यः वृषराशौ वर्तते। वृषराशिस्तु स्थिरराशिः। तत्र वृषराशौ अयं सूर्यः यदि तृतीये नवांशे स्यात् तर्हि तु न, किन्तु यदि अयं सूर्यः वृषराशौ पंचमे नवांशे स्यात् तर्हि अयं वर्गोत्तमनवांशे गतः इति वक्तुं शक्यते। यतो हि तस्मिन् नवांशे असौ सूर्यः नवांशचक्रे वृषराशौ एव स्थितो भविष्यति। कथनस्य अयमाशयः यत् जन्माङ्गचक्रे यः ग्रहः यस्मिन् राशौ स्यात् सः ग्रहः नवांशचक्रेपि तस्मिन्नेव राशौ यदि गच्छेत् तर्हि
असौ वर्गोत्तमनवांशगतः इति एवं वक्तुं शक्यते। यथा अस्माभिः चरराशिविषये पठितं, कल्प्यते चन्द्रः चरराशौ वर्तते, कल्पयतु तुलाराशौ अस्ति, तर्हि तुलाराशिः तु चरराशिः, तुलाराशौ प्रथमः नवांशः वर्गोत्तमनवांशः, तेन अयं चन्द्रः नवांशचक्रे, यतो हि अयं प्रथमे नवांशे अस्ति, अतः नवांशचक्रे तुलायामेव गत्वा तिष्ठति। इत्थं जन्माङ्गचक्रे अथ च नवांशचक्रे उभयोः अयं चन्द्रः एकस्मिन्नेव राशौ स्थितः जातः, अतः अयं चन्द्रः वर्गोत्तमनवांशगतः इति एवं वक्तुं शक्यते। अस्तु, तावत् अग्रे चलामः, द्विस्वभावराशिविषये पठामः। यदा कोऽपि ग्रहः द्विस्वभावराशिषु स्यात् तर्हि तत्र दुष्स्वभावराशौ यदि अयं नवमे नवांशे अर्थात अन्तिमे नवांशे गतः स्यात् तर्हि सः ग्रहः वर्गोत्तमनवांशे गतः इति वक्तुं शक्यते। एकम् उदाहरणं स्वीकुर्मः। कल्पयतु बुधः अस्ति, अयं बुधः मिथुनराशौ अस्ति, मिथुनराशिस्तु दुःस्वभावराशिः, तर्हि मिथुनराशौ यदा अयं बुधः नवमे नवांशे तिष्ठति तर्हि नवांशचक्रेपि अयं बुधः मिथुने एव तिष्ठति। अस्यां स्थितौ एवं वक्तुं शक्यते यत् अयं बुधः वर्गोत्तमनवांशगतो जातः इति। तर्हि चरराशिषु मेष, कर्कट, तुला, मकरेषु च प्रथमनवांशः वर्गोत्तमनवांशः, स्थिरराशिषु वृष, सिंह, वृश्चिक, कुंभेषु च पंचमनवांशाधिपतिः वर्गोत्तमनवांशेषः भविष्यति। अर्थात वृषराशौ प्रथमः नवांशः तु मकरस्य भवति, मकरात् पंचमराशिः वृषः भवति। जन्मकुण्डल्यां वृषराशिस्थितः ग्रहः नवमांशकुण्डल्यां वृषराशौ एव भविष्यति। अनेनैव प्रकारेण सिंह, वृश्चिक, कुंभराशिषु अपि भविष्यति। द्विस्वभावराशयः मिथुन, कन्या, धनु, मीनाः सन्ति। एतेषु राशिषु स्थिताः ग्रहाः यदि अन्तिमनवांशगताः स्युः तर्हि अन्तिमनवांशाधिपतयः वर्गोत्तमनवांशेषाः भवन्ति। अग्रे गच्छामः। तदर्थं बृहज्जातककारेण वराहमिहिरेण उच्यते वर्गोत्तमाश्चरगृहादिषु पूर्वमध्यपर्यन्तगाः शुभफला नवभागसंज्ञा। अर्थात चरगृहादिषु, चर, स्थिर, द्विस्वभाव गृहादिषु अर्थात राशिषु, एतेषु राशिषु क्रमशः पूर्व अर्थात प्रथमः, मध्य अर्थात पंचमः एवं अन्तगाः अर्थात नवमः नवांशः वर्गोत्तमनवांशः भवति। तस्य शुभफलम् इति संज्ञा अपि भवति। तदनन्तरं ग्रहाणां मूलत्रिकोणराशीन् पश्यामः। मित्राणि, यथा ग्रहाणाम् उच्चराशयः भवन्ति, वर्गोत्तमराशयः भवन्ति, तथैव ग्रहाणां मूलत्रिकोणराशयः अपि भवन्ति। तर्हि कस्य ग्रहस्य कः राशिः मूलत्रिकोणराशिः इति मनसि जिज्ञासा उदीयेत। बृहज्जातककारः वदति सिंहो वृषप्रथमषष्ठः याङ्गतौली कुम्भस्त्रिकोणभवनानि भवन्ति सूर्यात्। अर्थात सूर्यग्रहादारभ्य सिंहः, वृषः, प्रथमः अर्थात मेषः, षष्ठः अर्थात कन्या, हयाङ्गः अर्थात धनुः, तौलिः अर्थात तुला एवं कुम्भः इति एते राशयः क्रमेण सूर्यादिग्रहाणां मूलत्रिकोणराशयः भवन्ति। अर्थात सूर्यस्य सिंहराशिः मूलत्रिकोणराशिः, चन्द्रस्य वृषराशिः मूलत्रिकोणराशिः, मंगलस्य मूलत्रिकोणराशिः कः? मेषः, बुधस्य मूलत्रिकोणराशिः कन्या, गुरोः मूलत्रिकोणराशिः धनुः, शनेः शुक्रस्य मूलत्रिकोणराशिः तुला एवं शनेः मूलत्रिकोणराशिः कुंभराशिः भवति इति। अग्रे चलामः। नवांशाधिपतिविषयकानि च रहस्यानि स्पष्टीक्रियन्ते। तदनन्तरं मूलत्रिकोणराशयः ग्रहाणां के सन्ति इति अस्मिन् विषये उच्यते यत् सूर्यादिग्रहाणां क्रमेण सिंहः, वृषः, मेषः, कन्या, धनुः, तुला, कुम्भश्च
एते मूलत्रिकोणराशयः सन्ति। यदा सिंहराशौ सूर्यः, वृषराशौ चन्द्रः, मेषराशौ भौमः, कन्याराशौ बुधः, धनुराशौ गुरुः, तुलायां शुक्रः एवं कुंभे शनिः स्यात् तर्हि एते ग्रहाः स्वस्वमूलत्रिकोणराशिषु स्थिताः भवन्ति इति वक्तुं शक्यते। अत्र पुनः प्रश्नः समायाति यत् एकस्मिन्नेव राशौ ग्रहाः स्वामिनः उच्चाः मूलत्रिकोणाश्च कथं भवितुमर्हन्ति। भवन्तः जानन्ति एव यत् मंगलस्य मेषराशौ स्वामित्वं भवति, अर्थात् मेषराशिः मंगलस्य गृहम्। यदि मेषराशिः गृहं पुनः अयमेव मेषराशिः तस्य मंगलस्य मूलत्रिकोणराशिः कथं स्यात्। तथैव बुधस्य मिथुन कन्या राशि गृहराशिस्तः तयोः अन्यतरः कन्या राशिः तस्य बुधस्य गृहमपि अस्ति, उच्चमपि अस्ति, एवं मूलत्रिकोणमपि अस्ति। तत् कथं भवितुमर्हति इति एवं क्रमेण सर्वेषां ग्रहाणां कृते प्रश्नाः समायान्ति। यथा वृषराशौ चन्द्रः उच्चत्रिकोणौ च भवतः, अयं चन्द्रः वृषराशौ उच्चङ्गतोऽपि भवति। पुनः उक्तं यत् मूलत्रिकोणराशिरपि अयं वृषराशिः तस्य चन्द्रस्य कृते। सिंहराशौ सूर्यस्य स्वामी मूलत्रिकोणश्च अपि वर्तते। एतस्य समाधानं सारावल्यां श्रीमता कल्याणवर्ममहोदयेन अनेन प्रकारेण कृतं। तदनुसारेण सूर्यः सिंहराशेः आदितः विंशांशं यावत् मूलत्रिकोणस्य भवति। अर्थात् विंशांशं यावत् यदि सूर्यः भवति चेत् वक्तुं शक्यते यत् सूर्यः मूलत्रिकोणे अस्ति, न तु गृहे। तदनन्तरं सः गृहे वक्तुं शक्यते। एवमेव चन्द्रः वृषराशौ आदितः 3 अंशं यावत् उच्चस्य फलं करिष्यति। ततः अवशिष्टेषु 27 अंशेषु स्थितः चन्द्रः मूलत्रिकोणस्य फलं करिष्यति। भौमः मेषराशौ आदितः 18 अंशं यावत् मूलत्रिकोणः, शेष 12 अंशे स्वक्षेत्री भवति। बुधः कन्याराशौ 15 अंशं यावत् उच्चङ्गतः, तदनन्तरं 16 अंशतः 20 अंशं यावत् मूलत्रिकोणस्य, ततः अवशिष्टेषु 10 अंशेषु असौ बुधः कन्याराशौ स्वराशेः फलं करिष्यति। बृहस्पतिः धनुराशौ आदितः 13 अंशं यावत् मूलत्रिकोणस्य, तदनन्तरं स्वक्षेत्रस्य फलं करोति। शुक्रः 1/10 अंशं यावत् मूलत्रिकोणस्य, पुनः स्वक्षेत्रस्य तुलायां फलं करिष्यति। शनिः कुम्भराशौ आदितः 20 अंशं यावत् मूलत्रिकोणस्य फलं करिष्यति। अर्थात् यदि शनिः कुम्भराशौ आदितः 20 अंशाभ्यन्तरे वर्तते तर्हि शनिः मूलत्रिकोणे अस्ति, मूलत्रिकोणस्य फलं करिष्यति इति वक्तुं शक्यते। तदनन्तरं शेषांशेषु अयं स्वक्षेत्री भवति, अर्थात् स्वक्षेत्रस्य फलं करिष्यति। पूर्वम् अस्माभिः उक्तं यत् सप्तग्रहाणाम् उच्चनीचादि व्यवस्था कृता आदौ, तर्हि राहुकेतोर्विषये किं भविष्यति। राहोः उच्चस्थानं कुत्र, तस्य नीचस्थानं कुत्र इति एतेपि विषयाः समायान्ति मनसि। तर्हि उच्यते राहुः वृषराशौ उच्चङ्गतः, एवं कर्कराशौ वृषराशौ उच्चङ्गतः, एवं केतुः वृश्चिकराशौ उच्चङ्गतः भवति। तथैव राहुः वृश्चिकराशौ नीचङ्गतः, एवं केतुः वृषराशौ नीचङ्गतः भवति। लग्नादि 12 भावानाम् उपचयादि संज्ञा। मित्राणि, एतावता तु अस्माभिः ग्रहाणाम् उच्च नीच मूलत्रिकोण विषये ज्ञानम् अर्जितम्। सम्प्रति कुण्डल्यां तु 12 भावाः सन्ति, तेषां 12 भावानां विविधाः संज्ञाः अपि सन्ति। तासु संज्ञासु काश्चन तु तथा सन्ति यया तस्य भावस्य विषयोऽपि प्रकटितः भवति। तर्हि 12 भावानां पर्यायशब्दान् पश्यामः। तत्र लग्नादि 12 भावानां क्रमेण संज्ञाः एवं सन्ति। प्रथमभावस्य तनुः, द्वितीयभावस्य कुटुम्बः स्ववित्तः, तृतीयभावस्य सहोत्थः विक्रमः, चतुर्थभावस्य बन्धुः गृहं, पंचमभावस्य पुत्रः प्रतिभा, षष्ठभावस्य अरिः क्षतं, सप्तमभावस्य पत्नी चित्तोत्थः कामः,
अष्टमभावस्य मरणं रन्ध्रः छिद्रः नवमभावस्य शुभः गुरुः धर्मः दशमभावस्य मानम् आस्पदम् एकादशभावस्य भवः आयः एवं द्वादशभावस्य व्ययः ऋष्वश्च इति एताः संज्ञाः पर्यायशब्दाः सन्ति। तृतीय षष्ठ दशम एकादश भावानाम् उपचय संज्ञा अपि वर्तते। अर्थात तृतीयः भावः, षष्ठः भावः, एकादशः भावः तथा दशमः भावः एते भावाः उपचयाः इत्यपि उच्यन्ते। इयम् उपचय संज्ञा अनित्या अस्ति। तस्य अभिप्रायः अयमस्ति यत् यदि उपचय भावाः पापग्रहस्य स्वपत्युः शत्रुणा युक्तः दृष्टो वा स्यात् तदा तेषाम् उपचय संज्ञा न भवति। तदतिरिक्त भावाः अपचय संज्ञकाः भवन्ति। लग्नात् चतुर्थं स्थानम् अष्टमं च इति उभयोः चतुरस्र संज्ञा। लग्नात् सप्तमं स्थानं द्यूनं दशमं स्थानं खम् आज्ञा अपि च कथ्यते। एताः संज्ञाः व्यवहारार्थं ज्ञेयाः। तत्र श्लोकः वर्तते होरादयस्तनुकुटुम्बसहोत्थबन्धुः पुत्रारि पत्नीमरणानि शुभास्पदायाः ऋष्भाख्यमित्युपचयान्यरिकर्मलाभ दुश्चिक्य संगीतगृहाणि न नित्यमेके। एके अर्थात् अन्ये एवं वदन्ति इति कथनस्य अयमाशयः। सम्प्रति भावानां कण्टकादिसंज्ञाः। तत्र वराहमिहिरः पुनः वदति सप्तमलग्नचतुर्थखभानां कण्टककेन्द्रचतुष्टयसंज्ञा इति वराहमिहिरः वदति। अर्थात् सप्तम लग्न चतुर्थ एवं दशम भावानां कण्टकसंज्ञा अपि भवति, केन्द्रसंज्ञा अपि भवति एवं एते भावाः चतुष्टय इत्यपि उच्यन्ते। एषु भवनेषु क्रमेण कीट मनुष्य जलचर पशुराशयः बलिनः भवन्ति। अर्थात कीटराशयः अर्थात वृश्चिकः कर्कटश्च सप्तम भवने, मनुष्यराशयः नाम मिथुन कन्या तुला धनुपूर्वार्धम् एवं कुम्भः एते राशयः लग्ने स्थिताः सन्तः बलिनो भवन्ति। जलचरराशयः कर्कट मीन मकर परार्धाः चतुर्थस्थाने बलिनो भवन्ति। एवं पशवः अर्थात् चतुष्पदाः नाम मेष वृष सिंह धन्विपरार्ध मकर पूर्वार्धाः एते राशयः दशमस्थाः बलिनो भवन्ति। अत एव उच्यते तेषु यथाभिहितेषु बलाढ्या कीटनराम्बुचराः पशवश्च। तेषु केषु कण्टककेन्द्रचतुष्टय ये संज्ञाः येषां भावानाम् अर्थात् सप्तम लग्न चतुर्थ ख भावानाम् एतेषु भावेषु क्रमशः कीट नर अम्बुचर एवं पशवः बलिनः भवन्ति। सप्तम लग्न चतुर्थ दशम भावानां कण्टककेन्द्रचतुष्टयादि संज्ञा द्वितीय पंचम अष्टम एकादश भावानां पणफल संज्ञा तृतीय षष्ठ नवम द्वादश स्थानानाम् आपोक्लिममिति संज्ञा। तदतिरिच्य भावानाम् अन्याः अपि संज्ञाः उक्ताः। तद्यथा चतुर्थभावस्य हिबुकः अम्बुः सुखं वेश्मश्च। जामित्र संज्ञा वर्तते सप्तमभावस्य। सुतभं त्रिकोणं पंचमभावस्य संज्ञा। मेषूरण कर्म इति दशमभावस्य संज्ञा। तथैव उच्यते केन्द्रात् परं पणभरं परतश्च सर्वं आपोक्लिमं हिबुकमम्बुसुखं च वेश्म। जामित्रमस्तभवनं सुतभं त्रिकोणं मेषूरणं दशममत्र च कर्म विद्यात्। केन्द्रात् परं पणफलं प्रथम चतुर्थ सप्तम दशम भावाः ये भवन्ति ते केन्द्राः। ततः परम् अर्थात् द्वितीय पंचम अष्टम एकादश भावाः एते पणफलाः। ततः परं तृतीय षष्ठ नवम द्वादश भावाः आपोक्लिम संज्ञकाः। तदनन्तरं तु पूर्वमुक्तमेव यत् चतुर्थस्य हिबुक अम्बुसुख एवं वेश्म संज्ञा भवति, सप्तम भावस्य जामित्र संज्ञा भवति, अस्त संज्ञा अपि भवति, पुनः पंचम भावस्य सुत संज्ञा त्रिकोण संज्ञा, दशम भावस्य मेषूरण कर्म संज्ञा भवति। तेन इतोपि स्पष्टं भवति। अग्रे गच्छामः। लग्नादिराशीनां बलं। यदि लग्नं स्वामिना गुरुबुधाभ्यां युक्तं दृष्टं स्यात् तथा अन्यैः इतरैः पापग्रहैः युक्तं दृष्टं वा न स्यात्
तदा बली भवति। यदि इदं लग्नम् अन्यैः पापग्रहैः युक्तं दृष्टं वा स्यात् तदा पूर्वबलापेक्षया न्यूनं बलं भवति अस्य, अर्थात बलहीनो भवति। यदा उक्तद्वाभ्यां ग्रहाभ्यां युक्तः दृष्टः तदा मध्यमबली भवति। प्रसंगेऽस्मिन् बादरायणस्य वाक्यमिदं वर्तते, जीवस्वनाथ शशिजैर्युतदृष्टा बलवती होरा शेषैर्बलहीना स्याद् एवं भिन्नैस्तु मध्यबला इति। बलहीना यदि सर्वैः न वीक्षिता नैव युक्ता इति। केंद्रेषु अर्थात प्रथम चतुर्थ सप्तम दशम भावेषु स्थिताः सर्वे ग्रहाः बलिनः भवन्ति। पणफलस्थानेषु मध्यबलिनः एवं आपोक्लिमेषु बलहीनाः भवन्ति राशयः। द्विपदादिराशयः। द्विपद चतुष्पद कीटाः क्रमेण दिवारात्रौ द्वयोः सन्ध्ययोश्च बलिनः भवन्ति। यथा द्विपदराशयः मिथुनः तुला कन्या कुम्भः धनुपूर्वार्धं दिवसे बलिनः। चतुष्पदराशयः अर्थात मेषः वृषः सिंहः मकरपूर्वार्धं धन्विपरार्धञ्च रात्रौ बलिनः भवन्ति। कीटराशयः द्वयोः सन्ध्ययोः बलिनः भवन्ति। अत्र राशिबलप्रमाणविषये आचार्यैः पञ्चाङ्कान् आदि कृत्वा दशाङ्कान् यावत् चतुर्भिः गुणनेन क्रमेण मेषतः कन्यापर्यन्तं राशीनां मानम् आनीतम्। अर्थात पंचसंख्या यदि चतुर्भिः गुण्यते चेत् 20, षट् संख्या चतुर्भिः गुण्यते चेत् 24, सप्त संख्या चतुर्भिः गुण्यते चेत् 28, अष्ट संख्या चतुर्भिः गुण्यते चेत् 32, नव संख्या चतुर्भिः गुण्यते चेत् 36 एवं दशमे अर्थात दश संख्यायां चतुर्भिः गुणिते सति 40 इति एवं क्रमेण राशीनां मानानि भवन्ति। एतस्य विलोमं तुलातः मीनपर्यन्तं षड् राशीनां मानानि उदयमानानि वा भवन्ति। अर्थात मीनमेषयोः वृषकुम्भयोः मिथुनमकरयोः उदयमानं समानं भवति। तृतीयस्थानं दुश्चिक्यम् इत्यपि कथ्यते। तदतिरिच्य नवमस्थानस्य तपः त्रित्रिकोणः त्रिकोणः इत्यपि संज्ञा वर्तते। उपर्युक्तविषयाणां सुखज्ञानार्थं निम्नाङ्कितं चक्रं द्रष्टव्यम्। राशीनां मानज्ञानार्थचक्रे षड् राशीनां मानं योगे कृते सति 1800 कलामिता भवति। एवं 12 राशिमानानां योगः 600 एकविंशतिसहस्र कलामिततुल्यः भवति। यदि त्रयाणां राशीनां योगः क्रियते चेत् 600 300 कलामितः भवति। अहोरात्रयोः नक्षत्रषष्टिघटिकाः भवन्ति। यदि तस्य फलं क्रियते चेत् 600 सहस्रत्रय मितफलानि भवन्ति। अतः 12 राशयः मिथः अहोरात्रयोः यदि विभाज्यते तर्हि तस्यैव मानं स्वाक्षांश देशान्तरवशात् भवितुं शक्नोति। तदुक्तमपि बृहज्जातके। अत्र आदौ तु ग्रहाणां बलाबलविषये उक्तं यत् होरास्वामी गुरुज्ञवीक्षितयुता नान्यैश्च वीर्योत्कटा। अर्थात होरास्वामी अर्थात राशीशः अथवा लग्नेशः यदि गुरु ज्ञ अर्थात बुधः एताभ्यां वीक्षितः अर्थात दृष्टः अथवा युतः वा भवति एवं अन्यैः युतः दृष्टः वा न भवति तर्हि वीर्योत्कटः अर्थात बलवत्तमः भवति। तदतिरिच्य न्यूनबली भवति। तदनन्तरं भावेषु राशीनां द्विपदादिराशीनां बलम् उक्तं। ततः भावानाम् अपराः संज्ञाः यथा दुश्चिक्यं सहजं तपश्च नवमं त्राद्यं त्रिकोणं च तत्। एवं राशीनां मानमपि उक्तं यत् पूर्वार्धे विषयादः कृतगुणाः मानं प्रतीपं च तत्। अर्थात कृतेन अर्थात चतुर्भिः यदि गुण्यते चेत् राशीनाम् उदयमानानि लभ्यन्ते। सम्प्रति मेषादि 12 राशीनां वर्णाः। 12 राशिषु प्रथमो मेषः तदादिषु राशिषु यथाक्रमम् एते वर्णाः भवन्ति। तत्र मेषः रक्तः अर्थात लोहितवर्णः, वृषः श्वेतः अर्थात शुक्लवर्णः, मिथुनः शुकतनुनिभः अर्थात हरितः, कर्कटः पाटलः पाटलपुष्पवर्णः अर्थात ईषत् कृष्णरक्तवर्णीयः, सिंहः धूम्रपाण्डुरीषत् शुक्लः, कन्या विचित्रः अर्थात विचित्रवर्णः, तुला कृष्णवर्णः, वृश्चिकः
कनकसदृशः अर्थात सुवर्णवर्णः, धन्वी पिंगलः अर्थात पीतवर्णः, मकरः कर्बुरः अर्थात शुक्ल कपिल व्यामिश्रवर्णः, कुंभः बभ्रुः अर्थात नकुलवर्ण सदृशः, मीनः स्ववर्णः अर्थात मत्स्यवर्णः इत्यर्थः। येषां राशीनां ये ग्रहाः अधिपतयः सन्ति तेषां ग्रहाणां ताः दिशः अपि भवन्ति। तस्यां दिशि प्लवत्वम् अर्थात नीचत्वं भवति। अर्थात मेषवृश्चिकयोः भौमः अधिपतिः, तर्हि तस्य दक्षिण दिक् तत्र उभौ प्लवसंज्ञौ। वृषतुलयोः शुक्रः अधिपतिः, तस्य आग्नेयी दिक् तत्र तौ वृषतुलौ प्लवसंज्ञौ। मिथुनकन्ययोः बुधः अधिपतिः, अस्य तु उत्तरादिक्, तर्हि कर्कटस्य उत्तरे तयोः प्लवत्वम्। कर्कटस्य अधिपतिः चन्द्रः, तस्य वायवी दिक्, अतः कर्कटस्य वायव्यां प्लवत्वम्। धनुमीनयोः अधिपतिः जीवः, तस्य ऐशानी दिक्, तर्हि तयोः धनुमीनयोः ऐशान्यां प्लवत्वम्। सिंहस्य आदित्यः अधिपतिः, तस्य पूर्वादिक्, अतः सिंहस्य पूर्वदिशि प्लवत्वम्। मकरकुंभयोः अधिपतिः शनिः, तस्य पश्चिमादिक्, अतः तयोः मकरकुंभयोः पश्चिमदिशि प्लवत्वम्। एवं राशिस्वामिनो या दिक् तद्दिक् प्लवत्वं तस्य राशेः ज्ञेयम्। यथा पूर्वमुक्तं यत् मेषस्य अधिपतिः भौमः, तस्य दिक् दक्षिणा, अतः मेषस्य प्लवः दक्षिणदिशि भविष्यति। एतस्य प्रयोजनम् इदं यत् हृतनष्टवस्त्वादिषु तद्दिङ्मुखं चौरादेः गमनं भवति इति ज्ञातुं शक्यते। अन्यच्च एतेषां उपयोगः वा यात्रायां भवति। राशीनां वर्णबोधक श्लोकः उच्यते बृहज्जातकारेण वराहमिहिरेण। राशीनां वर्णविषये वराहमिहिरः वदति रक्तः श्वेतः शुकतनुनिभः पाटलो धूम्रपाण्डुश्चित्रः कृष्णः कनकसदृशः पिङ्गलः कर्बुरश्च बभ्रुस्वच्छः प्रथमभवनाद्येषु वर्णाप्लवत्वं स्वाम्या शाख्यं दिनकरयुतात् भाद्वितीयं च वेशिः। सम्प्रति विषयसङ्ग्रहः। मित्राणि, अस्मिन् अध्याये भवद्भिः ग्रहाणाम् उच्च नीच मूलत्रिकोण विषये ज्ञानं लब्धम्। भवद्भिः ज्ञातं यत् सूर्यादि प्रत्येकं ग्रहस्य कस्मिंश्चित् राशौ उच्चस्थानं, तस्मात् सप्तमराशौ नीचस्थानं च भवति। तथैव प्रत्येकं ग्रहस्य द्वयोः राश्योः स्वामित्वं तु भवति। तत्र तयोः राश्योः अन्यतरस्मिन् एकस्मिन् राशौ ते ग्रहाः मूलत्रिकोणस्यापि फलं ददति। यथा सूर्यः सिंहराशौ मूलत्रिकोणस्यापि फलं ददति, गुरुः धनुराशौ अपि मूलत्रिकोणस्य फलं ददाति। अयं धनुराशिः तस्य गुरोः गृहराशिः, अर्थात् धनुराशेः अधिपतिः अयं गुरुः, तर्हि अयं गुरुः तत्र स्वगृहस्यापि फलं ददाति, तथा केषुचित् अंशेषु अयं मूलत्रिकोणस्यापि फलं ददाति। एवमेव न केवलं ग्रहाणां मूलत्रिकोणादिविषये ज्ञानं लब्धं, प्रत्युत ग्रहाणां वर्गोत्तमविषयेपि ज्ञानं लब्धम्। अर्थात् चरराशिषु यदि प्रथमे नवांशे ग्रहाः भवन्ति चेत् ते वर्गोत्तमनवांशगताः भवन्ति। स्थिरराशिषु ये ग्रहाः पंचमे नवांशे भवन्ति ते वर्गोत्तमनवांशगताः। एवञ्च द्विस्वभावराशिषु ये ग्रहाः अन्तिमे नवांशे गताः भवन्ति नु ते वर्गोत्तमनवांशगताः भवन्ति। एतदतिरिच्य राशीनां दिक्प्लवत्वं, राशीनां दिशः विषयेपि भवता ज्ञानं लब्धम् इति अनेन मन्ये पाठेन भवतां ग्रहाणां विषये राशीनां विषये च ज्ञानं सम्यक्तया जातं स्यात् इति शं धन्यवादः।